माँ लक्ष्मी के दोनों वाहन यहाँ विराजमान हैं। माँ महालक्ष्मी के साथ, माँ महासरस्वती के साथ और कुबेर बाबा। 23 दिन के लगातार पूजन का आज 12वां दिन है, जिसे करने के लिए मेरे 8 ब्राह्मण मेरे साथ हैं। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि परिपालय माम्। हरिकर कल्मषनाशिनि कामिनि वैदिक रूपिणि वेदमये क्षीर समुद्भव मङ्गल रूपिणि मन्त्र निवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रित पादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि परिपालय माम्। जय वर वरसणि वैष्णवि भार्गवि मन्त्र स्वरूपिणि मन्त्रमयी सुरगण पूजित शीघ्र फलप्रद ज्ञान विकासिनि शास्त्रनुते भवभयहारिणि पाप विमोचनि साधु जनाश्रित पादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि परिपालय माम्। जय जय दुर्गति नाशिनि कामिनि सर्व फलप्रद शास्त्रमये जगद तुलग पदादि समावृत परिजन मंडित लोकनुते हरिहर ब्रह्म सुपूजित सेवित पाप निवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मि परिपालय माम्। हरिखग वाहिनि मोहिनि चक्रणि राग विवर्धिनि ज्ञानमये गुणगण वारिधि लोकहितैषिणि सप्तस्वर भूषानुते सकलसुरासुर देव मुनीश्वर मानव वन्दित पादयुते जय जय हे मधुसूदन कामिनि लक्ष्मि परिपालय माम्। जय कमलासिनि सद्गति दायिनि ज्ञान विकासिनि ज्ञानमये अनुदिन वर्जित कुङ्कुम घोषुर भूषित भासित भाजनुते कनकधरास्तुति वैभव वन्दित शङ्कर देशिक मान्नपदे जय जय हे मधुसूदन कामिनि विजय लक्ष्मि परिपालय माम्। प्रणत सुरेशरि भार्गवि भार्गवि शोक विनाशनि रत्नमये मणिमय भूषित कर्ण विभूषण शान्ति समावृत हर्षमुखे नवनिधि दायिनि कलिमल हारिणि कामित बल बल हस्तयुते जय जय हे मधुसूदन कामिनि विजय लक्ष्मि परिपालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि धुन्दु विनाद सुपूर्णमये घुम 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 शङ्खनिनाद सुवाद्यनुते वेद पुराण इतिहास पूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामे लक्ष्मीण पालय माम्। मत्स्यलक्ष्मी नमस्तुभ्यं वरदे कामरूपिणे विष्णुस्यारूढे भक्तमोक्षप्रदायिने शङ्खचक्रगदाहस्ते विश्वरूपिणि ते जया जगन्मात्रे च मोहिन्यै मङ्गलं शुभमङ्गलं मङ्गलं शुभमङ्गलं मङ्गलं शुभमङ्गलं मङ्गलं शुभमङ्गलं। बोलिए महालक्ष्मी मैया के जय।